श्रीरामाह्वयेव रक्तमनसां स्वस्मिन् भवद्वेषिणां रामो भून्मुनिमानसार्दनकृतां भीमो भवद्रक्षसां रामो भीमैति द्वयं च दहते नाम्नोर्जनामोदनात् रामायैव समस्तवेदशिरसां तत्त्वाय तस्मै नमः। संगमेश्वर भट्टाचार्यैः आन्ध्रदेशे सुप्रसिद्ध महापण्डितैः मधुरानाथी पञ्चलक्ष्म्युपरि महत्क्रोडपत्रमेकं विरचितं। तत्र साध्यतावच्छेदकावच्छिन्नत्वमित्यत्र शतकोटयः विरचिताः। पूर्वग्रन्थे परग्रन्थे च महान्तः विषयाः विचारिताः। तत्र मधुरानाथेन नन्मनुमिति हेतुव्याप्तिज्ञाने का व्याप्तिः न तावदव्यभिचरितत्वं तज्जनसाध्याभाववदवृत्तित्वं साध्योद्भिन्नसाध्याभाववदवृत्तित्वं साध्योत्प्रतीकान्योन्याभावासामानाधिकरण्यं सकलसाध्याभावोन्निष्ठाभावप्रतियोगित्वं साध्योदन्यावृत्तित्वं वा केवलान्वयीन्यभावात् इति नन्वित्यादिना अनुमिति हेतुव्याप्तिज्ञाने का व्याप्तिः इति व्याप्तिस्वरूपाशङ्का कृता। तत्र आशङ्कायाः समाधानं अत्रोच्यते इत्यादिना सिद्धान्तलक्षणे वक्ष्यते। अत्र परमतनिराकरणपूर्वकं सुमतव्यवस्थापनं क्रियते। परमते बह्व्यः व्याप्तयः प्रतिपादिताः। साध्याभावदवृत्तित्वं साध्योद्भिन्नसाध्याभावदवृत्तित्वं साध्योत्प्रतियोगिकान्योन्याभावासामानाधिकरण्यं सकलसाध्याभावोन्निष्ठाभावप्रतियोगित्वं साध्योदन्यावृत्तित्वं वा इति पञ्चव्याप्तयः तत्र अभिहिताः। अत्र किञ्चित् अनुमानमभिप्रेतं व्याप्तिः अव्यभिचरितत्वशब्दप्रतिपाद्य भिन्ना साध्याभावदवृत्तित्वरूप अव्यभिचरितत्वशब्दप्रतिपाद्य भेद साध्योद्भिन्नसाध्याभावदवृत्तित्वरूप अव्यभिचरितत्वशब्दप्रतिपाद्य भेद साध्योत्प्रतियोगिक अन्योन्याभावासामानाधिकरण्यरूप अव्यभिचरितत्वशब्दप्रतिपाद्य भेद सकलसाध्याभावोन्निष्ठ अभावप्रतियोगित्वरूप अव्यभिचरितत्वशब्दप्रतिपाद्य भेद साध्योदन्यावृत्तित्वरूप अव्यभिचरितत्वशब्दप्रतिपाद्य भेदकूटवत्वात्। एवं व्याप्तिः अव्यभिचरितत्वशब्दप्रतिपाद्य भिन्ना अव्यभिचरितत्वशब्दप्रतिपाद्य साध्याभाववदवृत्तित्वादि भेदकूटवत्वात् इति विशेष भेदकूटेन सामान्यभेदः अत्र शिशाधीशितः। यथा भूतलं घटसामान्याभाववत् घटी यावद्विशेषाभावात् इत्यत्र विशेषाभावस्य सामान्याभावसाधकत्वम् अनुभवसिद्धं वर्तते। तत्र हेतुरस्तु साध्यं मास्तु इति व्यभिचारशङ्कायां क्रियमाणायां तत्र कस्समाधिः पर्वतो वह्निमान् धूमादित्यत्र धूमरूपहेतुना वह्निः शेषाधीशितः। तत्र पर्वतो वह्निमान् धूमा इति अनुमानरचने धूमो अस्तु वह्निर्मास्तु इति व्यभिचारशङ्कायां कृतायां तत्र हेतुः व्यभिचारी चेत् साध्यसाधको न भवति। अतः व्यभिचारशङ्कानिवर्तकतर्कः तत्र अपेक्षितः। धूमोऽस्तु वह्निर्मास्तु इति व्यभिचारशङ्कायां क्रियमाणायां तत्र व्यभिचारशङ्कानिवर्तकतर्कः अपेक्षितः। स च तर्कः व्याप्तिव्यापकभावभङ्गलक्षणस्तर्कः कार्यकारणभावभङ्गलक्षणस्तर्कः इति द्विविधः वर्तते। यदि वह्निर्न स्यात् तर्हि धूमो वह्निजन्यो न स्यात् इति वह्निधूमयोः कार्यकारणभावभङ्गप्रसङ्गलक्षणस्तर्कः तत्र वर्तते। एतादृशतर्कवशात् धूमोऽस्तु वह्निर्मास्तु इति व्यभिचारशङ्का निवर्त्यते। तथा प्रकृतेऽपि व्याप्तिः अव्यभिचरितत्वशब्दप्रतिपाद्य भिन्ना अव्यभिचरितत्वशब्दप्रतिपाद्य साध्याभाववदवृत्तित्वादिभेदकूटवत्वात् इति अनुमाने अव्यभिचरितत्वशब्दप्रतिपाद्य साध्याभाववदवृत्तित्वादिभेदकूटवत्वं रूप हेतुरस्तु अव्यभिचरितत्वशब्दप्रतिपाद्य भेदो मास्तु इति व्यभिचारशङ्कायां तत्र तर्कः कीदृशः इत्युक्तौ दीहितकारैः सिद्धान्तलक्षणे यो यदि यावद्विशेषाभाववान् सदत्सामान्याभाववान् इति सामान्यमुखी व्याप्तिः प्रदर्शिता वर्तते। यदि साध्याभाववदवृत्तित्वादिभेदकूटवत्वं न स्यात् तर्हि अव्यभिचरितत्वशब्दप्रतिपाद्य भेदोऽपि न स्यात् इति व्याप्तिव्यापकभावभङ्गलक्षणस्तर्कः तत्र वर्तते। एतादृशतर्कवशेन साध्याभाववदवृत्तित्वादिभेदकूटवत्वमस्तु अव्यभिचरितत्वशब्दप्रतिपाद्य भेदो मास्तु इति व्यभिचारशङ्का निवर्त्यते। तथा चेत् अनुमानं
समीचीनमेव इत्युक्तम्। तत्र पुनराशंका काचन उदेति व्याप्तिः अव्यभिचरितत्वसिद्धप्रतिपाद्य भिन्ना अव्यभिचरितत्वसिद्धप्रतिपाद्य साध्याभाववदवृत्तित्वादिभेदकूटवत्वात् इत्येवम् अनुमानं वर्तते। तत्र व्याप्तिः पक्षः अव्यभिचरितत्वसिद्धप्रतिपाद्य भेदः साध्यः अव्यभिचरितत्वसिद्धप्रतिपाद्य साध्याभाववदवृत्तित्वादिभेदकूटवत्वम् हेतुः। व्याप्तिः पक्षश्चेत् पक्षतावच्छेदकम् किम् इति विचार्यते। पक्षतावच्छेदकम् व्याप्तित्वम् तच्च व्याप्तित्वरूपपक्षतावच्छेदकम् हेतुव्यापकसाध्यसामानाधिकरण्यत्वरूपम् वा साध्याभावदवृत्तित्वत्वरूपम् वा इति विचार्यते। यदि हेतुव्यापकसाध्यसामानाधिकरण्यत्वरूपम् पक्षतावच्छेदकम् अभ्युपेयते तत्र अव्यभिचरितत्वसिद्धप्रतिपाद्य भेदः सिद्ध एव। तथा च सिद्धसाधनम् भवति। सिद्धसाधनम् नाम पक्षे साध्यनिश्चयः मध्यस्थस्य पक्षे साध्यनिश्चये चेत् तादृश अनुमतिः तस्य नोत्पद्यते। अतः अनुमतिं प्रति सिद्धसाधनस्य प्रतिबन्धकत्वम् स च प्रतिपध्यप्रतिबन्धकभावः। एवं पर्वतो वह्निमान् इत्याकारक अनुमतिं प्रति पर्वतो वह्निमान् इति सिद्धेः प्रतिबन्धकत्वम्। तत्र प्रतिबद्धतावच्छेदकं किम् प्रतिबन्धकतावच्छेदकं किम् इति विवेचनीयम्। पर्वतत्वावच्छिन्न उद्देश्यतानुवृत्त उन्नित्वावच्छिन्न संयोगसम्बन्धावच्छिन्न विधेयताशाल्यनुमितित्वावच्छिन्नं प्रति पर्वतत्वावच्छिन्न विशेषतानुवृत्त उन्नित्वावच्छिन्न संयोगसम्बन्धावच्छिन्न प्रकारशाल निश्चयः प्रतिबन्धकः। निश्चयत्वेन सिद्धेः प्रतिबन्धकत्वम्। सिद्धि रूप निश्चयनिष्ठ प्रतिबन्धकतानुवृत्त प्रतिबद्धतावच्छेदकम् अनुमितित्वम् भवति, न तु तद्वत्वा बुद्धित्वम्। बाधनिश्चयादिनिष्ठ प्रतिबन्धकतानुवृत्त प्रतिबद्धतावच्छेदकम् तु तद्वत्वा बुद्धित्वम् भवति। एतद्वैलक्षण्यं वर्तते। अतः हेतुव्यापक साध्यसामानाधिकरण्यत्वरूप व्याप्तित्वम् यदि पक्षतावच्छेदकम् इष्यते तदा तत्र हेतुव्यापक साध्यसामानाधिकरण्यत्वावच्छिन्ने अव्यभिचरितत्वसिद्धप्रतिपाद्य भेदनिश्चयः वर्तते। अतः तत्र व्याप्तिः अव्यभिचरितत्वसिद्धप्रतिपाद्य भिन्ना इत्याकारक अनुमतेः नावकाशः। अतः हेतुव्यापक साध्यसामानाधिकरण्यत्वरूपम् व्याप्तित्वम् पक्षतावच्छेदकमिति वक्तुम् न शक्यते। यदि साध्याभावदवृत्तित्वत्वम् पक्षतावच्छेदकमिष्यते तदा अव्यभिचरितत्वसिद्धप्रतिपाद्यमेव अव्यभिचरित साध्याभावदवृत्तित्वम् भवति। अव्यभिचरितत्वसिद्धप्रतिपाद्य भेदो नास्ति। तत् साध्याभावत्पक्षः बाधो भवति। यदि साध्याभावदवृत्तित्वत्वरूपम् व्याप्तित्वम् पक्षतावच्छेदकमिष्यते तत्र अव्यभिचरितत्वशब्दप्रतिपाद्यत्वस्यैव सत्त्वात् अव्यभिचरितत्वशब्दप्रतिपाद्य भेदस्य अभावात् बाधनिश्चयः। एतादृश बाधनिश्चयस्तु व्याप्तिः अव्यभिचरितत्वसिद्धप्रतिपाद्य भिन्ना इत्याकारक अनुमतिं प्रति प्रतिबन्धको भवति। बाधनिश्चयस्य अनुमतिं प्रति प्रतिबन्धकत्वं कथमित्युक्तौ पर्वतो वह्निमान् इति प्रसिद्धस्थले प्रदर्श्यते। पर्वतत्वावच्छिन्न विशेषतान्वित वह्नित्वावच्छिन्न संयोगसम्बन्धावच्छिन्न प्रकारतशालि बुद्धित्वावच्छिन्नं प्रति पर्वतो वन्यभाववान् इत्याकारक बाधनिश्चयस्य पर्वतत्वावच्छिन्न विशेषतानुरूपित वह्नित्वावच्छिन्न संयोगसम्बन्धावच्छिन्न प्रतियोगिताक अभावत्वावच्छिन्न स्वरूपसम्बन्धावच्छिन्न प्रकारताशाल निश्चयत्वेन प्रतिबन्धकत्वम्। एवं साध्याभावदवृत्तित्वत्वम् व्याप्तित्वम् यदि पक्षतावच्छेदकमिष्यते तत्र अव्यभिचरितत्वशब्दप्रतिपाद्य भेदः निश्चित एव इति कृत्वा तत्र अनुमतिः नोत्पद्यते। उभयतः पाशारज्जुः हेतुव्यापक साध्यसामानाधिकरण्यत्वरूपम् व्याप्तित्वम् पक्षतावच्छेदकमिति वक्तुम् न शक्यते। साध्याभावदवृत्तित्वत्वरूपम् साध्याभाववदवृत्तित्वत्वरूपम् पक्षतावच्छेदकम् व्याप्तित्वमिति वक्तुमपि न शक्यते। तथा च कथम् एतादृश अनुमानं सङ्गच्छते। एतादृश अनुमानेन अव्यभिचरितत्वसिद्धप्रतिपाद्य भेदः कथं साधयितुं शक्यते इति आशंका भवति। तत्र समाधानम् उच्यते। वयं तु हेतुव्यापक साध्यसामानाधिकरण्यत्वं व्याप्तित्वं पक्षतावच्छेदकमिति न ब्रूमः। साध्याभावदवृत्तित्वरूपं व्याप्तित्वं पक्षतावच्छेदकमित्यपि न ब्रूमः। परन्तु अनुमतिजनकतावच्छेदकीभूत हेतुनिष्ठप्रकारतान्वित प्रकारतावत्वं व्याप्तित्वं तदेव पक्षतावच्छेदकम् इत्येवं ब्रूमः। तत्र हेतु अनुमतिजनकतावच्छेदकीभूत हेतुनिष्ठप्रकारतानुरूपित प्रकारता व्याप्तौ वर्तते। पर्वतो वह्निमान् इत्याकारक अनुमतिं प्रति वह्निव्याप्य धूमवान् पर्वतः इत्याकारक परामर्शः कारणम्। परामर्शे विशेष्यस्तु पर्वतः भवति। पर्वतनिष्ठविशेषतानुरूपित प्रकारता धूमे वर्तते। धूमनिष्ठप्रकारतानुरूपित प्रकारता व्याप्तौ वर्तते।
तथा च अनुमतिजनकः वह्निव्याप्यधूमवान् पर्वतः इति परामर्शः तत्र विशेषतः प्रकारताश्च सर्वाश्च विषयताः निरूपकतासम्बन्धेन परामर्शे जनके वर्तन्ते तथा च जनकतानिरूपित अवच्छेदकत्वं निरूपकतासम्बन्धावच्छेदकत्वं सर्वासु विषयतासु वर्तते तथा च अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतावती का भवति व्याप्तिरेव भवति एतादृश प्रकारतावत्वेन रूपेण अव्यभिचरितशब्दप्रतिपाद्यभेदः नैव सिद्धः एतादृश साध्याभावदवर्तित्वरूप व्याप्तिविशिष्टहेतुमत्वाज्ञानस्य अनुमतिजनकत्वं वा हेतुव्यापकसाध्यसामानाधिकरण्यरूपव्याप्तिविशिष्टहेतुमत्वाज्ञानस्य वा अनुमतिजनकत्वम् इति सन्दिह्यते एतादृश सन्देहदशायाम् अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतां च प्रकारत्वावच्छिन्ने अव्यभिचरितशब्दप्रतिपाद्य भेदोऽपि न सिद्धः भेदाभावोऽपि न निश्चितः इति सिद्धसाधनस्य बाधस्य च अवकाशो नास्ति तथा च एवम् अनुमानस्वरूपं फलितम् अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतां च प्रकारतावती अव्यभिचरितत्वशब्दप्रतिपाद्य भिन्ना अव्यभिचरितत्वशब्दप्रतिपाद्य साध्याभाववदवृत्तित्वादिभेदकूटवत्वात् इत्येवम् अनुमानं फलितं वर्तते तत्र अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतां च प्रकारतावती इत्युक्तौ अत्र सन्दिग्धा सिद्धिः कश्चन दोषो भवति सन्दिग्धा सिद्धिः इत्युक्तौ अव्यभिचरितत्वशब्दप्रतिपाद्य साध्याभावदवृत्तित्व व्याप्तिविशिष्टज्ञानस्य कारणत्वं वा अन्य अदृश्य परामर्शस्य अनुमतिजनकत्वं वा इत्युक्तौ अव्यभिचरितत्वशब्दप्रतिपाद्य भेदः अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतां च प्रकारत्वावच्छिन्ने सिद्धो न वा हेतुः पक्षे निश्चितश्चेत् तादृशहेतुना पक्षे साध्यं साधयितुं शक्यते धूमः पर्वते निश्चितश्चेत् निश्चितेन धूमेन पर्वते वह्निः साधयितुं शक्यते यदि धूमः हेतुरेव न सिद्धः कथं तेन साध्यं साधयितुं शक्यते तथा च अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतानुवृत्तप्रकारत्वाविच्छिन्नरूपव्याप्तौ अव्यभिचरितत्वशब्दप्रतिपाद्य भेदकूटवत्वस्य सन्दिग्धत्वेन सन्दिग्धासिद्धिः कश्चन दोषः वर्तते अतः एतादृशहेतुना साध्यं न सिद्ध्यति इति पुनराशङ्का उदेति तस्याशङ्कायाः समाधानं केवलान्वयिन्यभावात् इत्येवं हेतुः गृह्यते न हि अव्यभिचरितशब्दप्रतिपाद्य अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतां च प्रकारतावती अव्यभिचरितशब्दप्रतिपाद्य भिन्न केवलान्वयिन्यभावात्युक्तौ केवलान्वयनिरूपितवृत्तित्वाभावात् इति इदानीं स्वरूपासिद्धिः पुनरायाति एकाम् असिद्धिं परिहर्तो द्वितीयापत्तिः सन्दिग्धासिद्धिं परिहरतः द्वितीयापत्तिः स्वरूपासिद्धिः भवति अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतां च प्रकारतावती व्याप्तिः केवलान्वयिन्यपिदं वाच्यं ज्ञेयत्वाच्यत्र ज्ञेयत्वरूपहेतावप्यस्ति तत्र केवलान्वयनिरूपितवृत्तित्वमेव वर्तते केवलान्वयनिरूपितवृत्तित्वाभावो नास्ति अतः स्वरूपासिद्धिः जाता तथा च कथम् अनेन हेतुना अव्यभिचरितशब्दप्रतिपाद्य भेदः व्याप्तिरूपपक्षे साधयितुं शक्यते इति पुनराशङ्का स्यात् तत्र एतादृश आशङ्कायाः परिहारः एवं वक्तव्यो भवति अस्माभिः साध्याभावदवृत्तित्वं पक्षः अव्यभिचरितत्वशब्दप्रतिपाद्य भेदः साध्यः इति क्रियते तथा न वक्तुं शक्यते व्याप्तिः अनुमतित्वं साध्याभावदवृत्तित्वं पक्षतावच्छेदिकीकृत्य साध्याभावदवृत्तित्वम् अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतां च प्रकारत्वावच्छिन्नप्रतियोगिताकभेदवती केवलान्वयनिरूपितवृत्तित्वाभावात् इदानीं साध्याभावदवृत्तित्वं पक्षत्वेन नैव गृहीतं परन्तु अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतां च प्रकारतावती पक्षः प्रकारतावत्वं पक्षतावच्छेदकं साध्याभावदवृत्तित्वभिन्ना साध्योद्भिन्न साध्याभावदवृत्तित्वभिन्न साध्योत्प्रतियोगिकान्योन्याभावा सामानाधिकरण्य भिन्न सकल साध्याभावनिष्ठाभाव प्रतियोगित्वभिन्न साध्योदन्यावृत्तित्वभिन्न केवलान्वयनिरूपितवृत्तित्वाभावात् अनुमतिजनकतावच्छेदिकीभूत प्रकरण केवलान्वयनिरूपितवृत्तित्वाभावादित्युक्तौ साध्याभावदवृत्तित्वरूपव्याप्तौ केवलान्वयवृत्तित्वाभावः वर्तते अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतां च प्रकारत्वावच्छिन्ने केवलान्वयनिरूपितवृत्तित्वाभावो नास्ति साध्याभावदवृत्तित्वत्वे केवलान्वयनिरूपितवृत्तित्वाभावो वर्तते इदानीम् अनुमतिजनकतावच्छेदिकीभूत हेतुनिष्ठप्रकारतावच्छिन्नप्रतियोगिताकभेदः साध्याभावदवृत्तित्वत्वावच्छिन्ने
सिद्धः तथा च अनुवदनक व्याप्तौ अनुवदनकतावच्छिदिके भूत हेतुनिष्ठप्रकारत्वावच्छिन्ने अव्यभिचरितत्वशब्दप्रतिपाद्य भेदः खलु शिशाधिष्ठितः भवद्भिः साध्याभावदवृत्तित्वत्वावच्छिन्ने अनुवदनकतावच्छिदिके भूत हेतुनिष्ठप्रकारत्वावच्छिन्न प्रतियोगिताभेदः साधितः कथं तादृशप्रकारत्वावच्छिन्ने अव्यभिचरितशब्दप्रतिपाद्यभेदः सिद्धो भवति इति पुनराशंका उदेति तत्र समाधानमुच्यते तत्र एतादृश साध्याभावदवृत्तित्वत्वावच्छिन्ने अनुमतिजनकतावच्छिदिकीभूत हेतुनिष्ठप्रकारतानुत प्रकारत्वावच्छिन्न प्रतियोगिताकभेदे सिद्धे सति अर्थात्व अनन्तरं मानसबोधो भवति अनुमतिजनकतावच्छिदिकीभूत हेतुनिष्ठप्रकारतानुत प्रकारतावती अव्यभिचरितशब्दप्रतिपाद्यभिन्ना इत्येवम् अनुमतिः मानसबोधः अनन्तरं जायते तथा च व्याप्तिः अव्यभिचरितत्वशब्दप्रतिपाद्य भिन्ना अव्यभिचरितत्वशब्दप्रतिपाद्य साध्याभाववदवृत्तित्वादि भेदकूटवत्वात् इत्यनुमानं सुष्ठोक्तं भवति इति एवं मधुरानाथेन यदुक्तं तादृश अनुमानं सम्यक् भवति तत्र एवं अनुमानविचारः एतावत्पर्यन्तम् अवसितः साध्याभाववदवृत्तित्वम् इत्येवं पञ्चलक्षणेषु एकं प्रथमं लक्षणं वर्तते तत्र इदमाशङ्क्यते साध्याभाववदवृत्तित्वं साध्यस्याभावः साध्याभावो अस्यास्ति साध्याभाववान् चेवं षष्ठी तत्पुरुषानन्तरं मतु प्रत्ययः स्वीकृतः तत्र साध्यस्य अभावः यत्रासु साध्याभावः इति बहुरीः स्वीकारेऽपि साध्याभावाधिकरणम् इत्यर्थः लभ्यते साध्यस्याभावः साध्याभावोऽत्रास्ति साध्याभाववानिति मतुपि स्वीकारेऽपि साध्याभावाधिकरणम् इत्येवार्थः भवति तत्र मतुपु स्वीकारः अनावश्यकः तद्बोधक बहुरीः सत्त्वात् तत्र अनुशासनं किम् न कर्मधारयान्मत्वर्थीयो बहुरीयश्चेत् तदर्थप्रतिपत्तिकरः इत्येवम् अनुशासनं वर्तते तत्र न कर्मधारयात् बहुरीहितरसमासात् मतुप्रत्ययो न भवति इदानीं साध्यस्याभावः साध्याभावो अस्यास्ति साध्याभाववानिति षष्ठी तत्पुरुषानन्तरं मतुः स्वीकृतः तदर्थबोधक बहुरीः अत्र वर्तते साध्यस्याभावः यत्रासु साध्याभावः इति अतः एतद् असङ्गतम् इत्याशङ्का अनुशासनविरोधात् एतादृश अनुशासनम् अनित्यं क्वचित् बाधकं भवति क्वचित् न बाधकम् अत्र बाधकं न भवति अतः साध्याभाववतो इत्युक्तम् यदि समाधानमुच्यते साध्याभावदवृत्तित्वमित्यत्र मधुरानाथेन वृत्तस्याभावो अवृत्तं साध्याभावतो वृत्तं साध्याभावदवृत्तं साध्याभावदवृत्तमस्यास्ति साध्याभावदवृत्ति इत्येवं षष्ठीतत्त्वं मतुः स्वीकृतः तत्र न कर्मधारयान्मत्वर्थीयो बहुरीयश्चेत् तदर्थप्रतिपत्तिकरः इति तादृश अनुशासनविरोधः तत्र आशङ्कितः तादृश आशङ्का न स्यात् तादृश अनुशासनस्य अनित्यत्वात् यथा साध्याभाववतो इत्यत्र अनुशासनविरोधो नास्ति अनुशासनस्य अनित्यत्वात् तत्रापि अनुशासनं न प्रवर्तते तादृश आशङ्का कथं तादृश अनुशासनविरोधः आशङ्कितः इति पुनः आशङ्का स्यात् तत्र समाधानमुच्यते मधुपु प्राशिस्त्ये मतुप्रत्ययो विहितः प्राशिस्त्यं साध्याभाववतो इत्यत्र साहितावच्छेदिकावच्छिन्नप्रतियोगिताकत्वमेव अभावनिष्ठं सादृश्यं प्राशिस्त्यं ಈ ಪ್ರಾಶಿಷ್ಟ್ಯವಿಶಿಷ್ಟ ಸಾಧ್ಯಾಭಾವಾಧಿಕರಣಬೋಧಃ ಮತುಪ್ರತ್ಯಯೇನ ಭವತಿ ಸಾಧ್ಯಾಭಾವವತು ಸಾಧ್ಯಾಭಾವಃ ಸ್ಯಾಸ್ತಿ ಸಾಧ್ಯಾಭಾವವಾನ್ ಇತ್ಯೇವಂ ಮತು ಸ್ವೀಕಾರೆ ಸಾಧ್ಯಾಭಾವೇ ಸಾಹಿತಾವಚ್ಛೇದಿಕಾವಚ್ಛಿನ್ನ ಪ್ರತಿಯೋಗಿತಾಕತ್ವರೂಪ ಪ್ರಾಶಿಷ್ಟ್ಯವಿಶಿಷ್ಟ ಸಾಧ್ಯಾಭಾವಾಧಿಕರಣಂ ಇಚ್ಛಾಕಾರಕಬೋಧೋ ಭವತಿ ಸಾಧ್ಯಸ್ಯಾಭಾವಃ ಸಾಧ್ಯಾಭಾವಃ ಸಾಧ್ಯ ಅಭಾವಃ ಯತ್ರಾಸು ಸಾಧ್ಯಾಭಾವಃ ಇತಿ ಬಹುರಿಃ ಸ್ವೀಕಾರೆ ಸಾಧ್ಯನಿಷ್ಠ ಪ್ರತಿಯೋಗಿತಾಕಾಭಾವಾಧಿಕರಣಂ ಇಚ್ಛಾಕಾರಕಬೋಧ एव जायते साहितावच्छेदिकावच्छिन्न प्रतियोगिताकत्वरूपं प्राशिष्यं तत्र नैव प्रतिपाद्यते अतः मधुपु स्वीकारे यादृशार्थबोधो भवति तादृशार्थबोधकबहुरीः असत्त्वात् तत्र साध्याभाववतो इति मधुस्वीकारः युज्यते अतः अत्र न कर्मधारयान् मत्वर्थीयः इति अनुशासनस्य विरोधो नास्ति इति मधुरानाथेन तादृश आशङ्का नैव कृता साध्याभावद अवृत्तित्वमित्यत्र तु तादृशाशङ्का कृता तैः वृत्तस्याभावो अवृत्तं साध्याभावतो अवृत्तं साध्याभावदवृत्तं साध्याभाववदवृत्तं साध्याभावदवृत्तमस्यास्ति साध्याभावदवृत्ति तस्य भावः साध्याभावदवृत्तित्वम् इति
तत्र तु साध्याभावतः वृत्तिः न यत्र इति बहुरिहिः तत्र वर्तते। बहुरिहौ नैपदं तत्र वर्तते। नैपस्ताप्याभावे अन्वयिनः अन्वयितावच्छेदिकावच्छिन्नप्रतियोगितागतसम्बन्धेनैव अन्वयः। अभावपदोपस्थाप्ये अभावे अन्वयिनः स्वनिष्ठप्रतियोगितागतसम्बन्धेन अन्वयः इत्येव नियमः वर्तते। साध्याभावतः न वृत्तिः इत्युक्तौ वृत्तिपदार्थः नैपस्थाप्याभावे वृत्तितात्वावच्छिन्नप्रतियोगितागतसम्बन्धेनैव अन्वयो भवति। साध्याभावद अवृत्तित्वमति मतुपस्वीकारेऽपि वृत्तितात्वावच्छिन्नप्रतियोगितागतरूप वृत्तित्वाभावनिष्ठं वृत्तितात्वावच्छिन्नप्रतियोगितागतरूपं प्राशस्त्यं बोधते। तच्च प्राशस्त्यं साध्याभावतो नावृत्तिर्यत्रासौ इति बहुरीः स्वीकारेऽपि नैपस्थाप्याभावे अन्वयिनो अन्वयितावच्छेदिकावच्छिन्नप्रतियोगितागतसम्बन्धेन अन्वयः इति नैव स्वीकारात् वृत्तितात्वावच्छिन्नप्रतियोगितागत्वम् अभावे बहुरीः नापि प्रतिपादयितुं शक्यते। अतः न कर्मधारयान्मत्वर्थयः बहुरीश्चेत् तदर्थप्रतिपत्तिकरः इति अनुशासनविरोधः तत्राशङ्कितः। तत्रापि समाधानमुक्तम्। साध्याभाववतो इत्यत्र तादृश आशङ्कायाः अवकाशो नास्ति इत्युक्तम्। तत्र एवम् एतादृश नियमस्वीकारे युक्तिः का? नैपस्थाप्याभावे अन्वयिनः अन्वयितावच्छेदकावच्छिन्नप्रतियोगितागतसम्बन्धेनैव अन्वयः इति। अभावपदोपस्थाप्य तु अन्वयिनः स्वनिष्ठप्रतियोगितागतसम्बन्धेन अन्वयति। किमर्थं स्वीकृतः? नैपस्थाप्याभावे अन्वयिनः अन्वयितावच्छेदकावच्छिन्नप्रतियोगितागतसम्बन्धेन अन्वयः इति नियमः अवश्यं स्वीकरणीयः। यदि तादृश नियमः न स्वीक्रियते नीलघटो न घटः इति व्यवहारः वर्तते। नीलघटो न घटः इत्यत्र नैपस्थाप्याभावे अभावे अन्योन्याभावे भवतु। न घटः इत्युक्तौ पीतघटभेदः नीलघटे वर्तते। एतादृशी वाक्यजन्यबोधः घटनिष्ठप्रतियोगिताकभेदवान् नीलघटः इति वाक्यजन्यबोधः परमैव। परमात्मं तत्प्रकारकत्वं किञ्चित् घटनिष्ठप्रतियोगिताकभेदवति नीलघटे तादृश भेदप्रकारकत्वात् तादृश वाक्यजन्यबोधस्य परमात्वात् परमाजनकत्वात् नीलो घटो न घटः इति वाक्यस्य प्रामाण्यापत्तिः स्यात्। एतादृश वाक्यस्य प्रामाण्यं प्रामाणिकैः नाभ्युपगम्यते। अतः नैपस्थाप्याभावे अन्वयिनो अन्वयितावच्छेदकावच्छिन्नप्रतियोगितागतसम्बन्धेनैव अन्वयः इति नियमं स्वीकृत्य तादृश व्यवहारस्य प्रामाण्यापत्तिः परिहर्तव्या भवति। एवञ्च नीलघटो न घटः इत्यत्र नैपस्थाप्य अभावे अन्वयिनो घटस्य अन्वयितावच्छेदकावच्छिन्नप्रतियोगितागतसम्बन्धेनान्वये स्वीक्रियमाणे तत्र अन्वयी घटः तादृशघटः नैपस्थाप्याभावे घटत्वावच्छिन्नप्रतियोगितागतसम्बन्धेनान्वेति इति वक्तव्यम्। तथा च नीलघटो न घटः इत्यत्र बोधः नीलघटः घटत्वावच्छिन्नप्रतियोगिताभावो वा भेदवान् इति भवति। नीलघटे घटो न इति भेदो न भवति। घटप्रतियोगिकभेदवान् इति भवति। घटत्वावच्छिन्नप्रतियोगिताकभेदवान् इति तु न भवति। अतः घटत्वावच्छिन्नप्रतियोगिताकभेदाभाववति नीलघटे भेदाभाववति भेदप्रकारकत्वात् तादृश वाक्यजन्यबोधस्य अप्रमात्वात् अप्रमाजनकत्वेन तादृश वाक्यस्य अप्रामाण्यमेव इति तादृश प्रामाण्यापत्तिपरिहारः एतादृश नियमस्य प्रयोजनम्। अभावपदोपस्थाप्य तु अन्वयिनः स्वनिष्ठप्रतियोगितागतसम्बन्धेनैव अन्वयः। एकघटवती घटाभाववतु इति व्यवहारः वर्तते। एकघटवती घटाभाववातु इत्येवम् घटनिष्ठप्रतियोगिताभावः नीलघटवती घटनिष्ठप्रतियोगिताभाववती इति प्रतीतिः वर्तते। अतः अभावपदोपस्थाप्ये अभावे प्रतियोगिनः सुनिष्ठप्रतियोगितागतसम्बन्धेन अन्वयः इति एवं तत्र महान् विचारः तत्र कृतः। इदानीं पञ्चलक्षणेषु आदिमं साध्याभाववदवृत्तित्वम् इति लक्षणम्। साध्याभाववदवृत्तित्वम् इत्यत्र साध्याभाववदवृत्तित्वम् वृत्तितायां हेतुतावच्छेदकसम्बन्धावच्छिन्नत्वं निवेशनीयम्। अन्यथा पर्वतो वह्निमान् धूमादित्यत्र
साध्याभावाधिकरण रूपता वर्तितात्वावच्छिन्न प्रज्योता का भावः इत्युच्यमाने वन्यभावाधिकरण हरदन रूपता वर्तित्वं वर्तते कालिक संबंधेन धूमे वन्यभावाधिकरणं धूमावि अवयवोऽपि भवति तत्र समवाय संबंधेन धूमः वर्तते साध्याभावाधिकरण रूपित वृत्तित्वस्यैव संबंध सामान्यावच्छिन्न वृत्तित्वस्यैव धूमे सत्त्वात् वृत्तित्वाभावाभावात् अव्याप्त्यर्थः हेतुतावच्छिदक संबंधावच्छिन्नत्वं साध्याभावाधिकरण रूपित वृत्तितायां निवेशितम् इदानीं लक्षणं साध्याभावाधिकरण रूपित हेतुतावच्छिदक संबंधावच्छिन्नाया वृत्तिता तादृश वृत्तितात्वावच्छिन्न प्रज्योता का भावः व्याप्तिः इति पर्यवस्यति वन्यभावाधिकरण धूमे धूमन रूपित समवाय संबंधावच्छिन्न वृत्तित्वस्य धूमे सत्त्वेपि हेतुतावच्छिदके भूत संयोग संबंधावच्छिन्न वृत्तित्वस्य धूमे अभावात् तादृश वृत्तित्वाभावो धूमे अस्ति इति लक्षणसमन्वयः भवति हेतुतावच्छिदक संबंधावच्छिन्नत्वं कीदृशम् इति तत्र न्यूनवारक पर्याप्तिः इतरवारक पर्याप्तिश्च अन्वेषणीया भवति हेतुतावच्छिदक संबंधावच्छिन्नत्वं संसर्गता पर्याप्तिः न्यूनवारक पर्याप्तिः इतरवारक पर्याप्तिः हेतुतानुरूपित संसर्गतावच्छिदकता पर्याप्त्यधिकरण धर्मावच्छिन्नत्वे अस्ति हेतुतानुरूपित संसर्गता अनवच्छिदक धर्म अनवच्छिन्नत्वं संसर्गताया अन्वेषणीयम् पर्वतो वह्निमान् धूमादिचित्र हेतुतावच्छिदक संबंधः संयोगः हेतुतानुरूपित संसर्गता कुत्र वर्तते संयोगे वर्तते संसर्गतावच्छिदकं संयोगत्वं संसर्गतावच्छेता पर्याप्त्यधिकरणधर्मः संयोगत्वं तदवच्छिन्ना संसर्गता भवति हेतुतानुरूपित संसर्गता अनवच्छेदकं किं भवति कालिकत्व स्वरूपत्वादिकं तदनवच्छिन्ना च भवति एवञ्च हेतुतानुरूपित संसर्गतावच्छेता पर्याप्त्यधिकरणधर्मावच्छिन्नत्वे अस्ति हेतुतानुरूपित संसर्गता अनवच्छेदकधर्म अनवच्छिन्नत्वमेव संसर्गतायाम् एतादृश पर्याप्तिद्वयम् तत्र विचार्यते हेतुतानुरूपित संसर्गतावच्छेता पर्याप्तिधिकरण धर्मावच्छिन्नत्वे अस्ति इति सत्यन्तानुपादाने पर्वतो वह्निमान् पर्वतानुयोग समवाय संबंधेन द्रव्यत्वात् इत्येवम् एकं स्थलं वर्तते पर्वतो वह्निमान् पर्वतानुयोग समवायेन द्रव्यत्वात् तत्र सध्येत्रैव पर्वतानुयोग समवायेन द्रव्यत्वं नवद्रव्येषु वर्तते पर्वतानुयोग समवायेन द्रव्यत्वं कुत्र वर्तते पर्वते वर्तते तत्र वह्निः संयोगेन वर्तते अयं सध्येत्रैव हेतुतानुरूपित संसर्गता अनवच्छेदक धर्मानवच्छिन्नाया संसर्गता तार संसर्गता का या वर्तिता तार ही वृत्तित्वाभावो व्याप्तिः इत्युक्तौ वर्तितौ तत्र पर्वतो वह्निमान् पर्वतानुयोग समवायेन द्रव्यत्वादित्यत्र वन्यभावाधिकरणं हरदादिः तत्र पर्वतानुयोगत्वं परित्यज्य हेतुतानुरूपित संसर्गता अनवच्छेदक संयोगत्वात् जनवच्छिन्नाया संसर्गता केवल शुद्ध समवायत्वावच्छिन्ना संसर्गता तार संसर्गता का वर्तिता शुद्ध समवाय संबंधेन वन्यभावाधिकरण हरदादौ द्रव्यत्वं वर्तते वृत्तित्वाभावो नास्ति च व्याप्तिः अतः न्यूनवारक पर्याप्तिः निवेशनीया भवति न्यूनं गृहीत्वा पर्वतानुयोग समवायस्य हेतुतावच्छिन्न संबंधत्वे पर्वतानुयोगत्वं परित्यज्य केवल समवायत्वावच्छिन्न संसर्गता वर्तितामादाय तत्र अव्याप्तिरभीत अतः हेतुतानुरूपित संसर्गतावच्छेता पर्याप्त्यधिकरणधर्मावच्छिन्न संसर्गता वर्तित्वाभावः तत्र हेतुतानुरूपित संसर्गता कुत्र वर्तते पर्वतानुयोग समवाये संसर्गतावच्छेता पर्वतानुयोगत्वे समवायत्वे च हेतुतानुरूपित संसर्गतावच्छेता पर्याप्त्यधिकरणधर्मावच्छिन्न संसर्गता वर्तित्वाभावः इत्युक्तौ यद्यपि वन्यभावाधिकरणं हरदादिः तत्र समवाय संबंधावच्छिन्न वृत्तित्वं द्रव्यत्वे वर्तते पर्वतानुयोगत्व समवायत्व धर्मद्वयावच्छिन्न संसर्गता वर्तिता नास्ति इति नाव्याप्तिः इति वक्तुं शक्यते तत्र प्रतियोगिनः प्रसिद्धत्वे अभावः प्रसिद्धो भवति प्रतियोगिन एव प्रसिद्धत्वे अभावः कथं प्रसिद्ध्यति इत्याशङ्का भवति वन्यभावाधिकरणं यद्यपि हरदः तन्निरूपित पर्वतानुयोगत्व समवायत्व धर्मद्वयावच्छिन्न संसर्गता वर्तिता भवति वा प्रसिद्ध्यति वा नैव प्रसिद्ध्यति यदि हरदादौ पर्वतानुयोग समवाय संबंधेन कश्चन पदार्थः स्यात् तदा तन्निरूपित पर्वतानुयोगत्व समवायत्व धर्मद्वयावच्छिन्न संसर्गता वर्तिता प्रसिद्ध्यति नैव प्रसिद्ध्यति अप्रसिद्ध्या पुनः अव्याप्तिः स्यादेव इति चेत् सत्तावान् द्रव्यत्वा इत्यत्र उत्तरत्र
ಸಾಧ್ಯಾಭಾವ ನಿರೂಪಿತ ಹೇಲ್ತಾವಚ್ಛಿದ ಸಂಬಂಧಾವಚ್ಛಿನ್ನ ವೃತ್ತಿತ್ವಾಭಾವ ಇತ್ಯುಕ್ತೌ ಸತ್ತಾಭಾವವತ್ ಸಾಮಾನ್ಯಾಧಿಕಂ ತನ್ನಿರೂಪಿತ ಸಮವಾಯ ಸಂಬಂಧಾವಚ್ಛಿನ್ನ ವೃತ್ತಿತ್ವ ನ ಪ್ರಸಿದ್ಧತಿ ಅವ್ಯಾಪ್ತಿಮಿ ಅಭಿಧಾಯ ತತ್ರ ವೃತ್ತಿತಾಯಾಂ ಹೇತುತಾವಚ್ಛಿದ ಸಂಬಂಧಾವಚ್ಛಿನ್ನತ್ವಂ ಪರಿತ್ಯಜ್ಯ ವೃತ್ತಿತ್ವನಿಷ್ಠ ಪ್ರತಿಯೋಗಿತಾಯಾಂ ಹೇತುತಾವಚ್ಛಿದ ಸಂಬಂಧಾವಚ್ಛಿನ್ನ ವೃತ್ತಿತ್ವ ಪ್ರತಿಯೋಗ ಸ್ವರೂಪ ಸಂಬಂಧಾವಚ್ಛಿನ್ನತ್ವಂ ನಿವೇಶಯಿಷ್ಯತೆ ಮಧುರಾನಾಥೇನ ತದ್ವತ್ ಪ್ರಕೃತೇಪಿ ಹೇತುತಾನುರೂಪಿತ ಸಂಸರ್ಗತಾವಚ್ಛೇದ ಪರ್ಯಾಪ್ತ ಹೃದಮಾವಚ್ಛಿನ್ನ ಸಂಸರ್ಗತಾಗ ವೃತ್ತಿತ್ವ ಪ್ರತಿಯೋಗ ಸ್ವರೂಪ ಸಂಬಂಧಾವಚ್ಛಿನ್ನತ್ವಮೇವ ವೃತ್ತಿತ್ವನಿಷ್ಠ ಪ್ರತಿಯೋಗಿತಾಯಾಂ ನಿವೇಶ್ಯತೆ ಇತಿ ನ ಕೋಪಿ ದೋಷ ಪದಮಾದಧಾತಿ